ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ ಹರಿಃ ಓಂ ನಮಃ ತೇ ರುದ್ರಮನ್ಯವೇ ಉತೋ ಇತಿ ತೇ ಇಷವೇ ನಮಃ ನಮಃ ತೇ ಅಸ್ತು ಧನ್ಮನೆ ಬಾಹುಭ್ಯಾಮಿತಿ ಬಾಹುಭ್ಯಾಂ ಉತ ತೇ ನಮಃ ಯಾ ತೇ ರುದ್ರ ಯಾ ತೇ ಇಷುಃ ಶಿವತಮೇತಿ ಶಿವತಮಾ ಶಿವಂ ಬಭೂವ ತೇ ಧನುಃ ಶಿವಾ ಶರವ್ಯಾ ಯಾ ತವ ತಯಾ ನಃ ರುದ್ರ ಮೃಡಗ ಯಾ ತೇ ರುದ್ರ ಶಿವಾ ತನೂಃ ಅಘೋರ ಅಪಾಪಕಾಶಿನೀತ್ಯಪಾಪಕಾಶಿನೀ ತಯಾ ನಃ ತನುವಾ ಶಂತಮಯೇ ದಿಶಂ ತಮಯಾ ಗಿರಿಶಂತೇತಿ ಗಿರಿಶಂತ ಅಭೀತಿ ಚಾಕಶೀಃ ಯಾಂ ಇಷುಂ ಗಿರಿಶಂತೇತಿ ಗಿರಿಶಂತ ಹಸ್ತೆ ಬಿಭರ್ಷಿ ಅಸ್ತವೆ ಶಿವಾಂ ಗಿರಿತ್ರೇತಿ ಗಿರಿತ್ರ ತಾಂ ಕುರು ಮಾ ಹಿಗುಂಸೀಃ ಪುರುಷಂ ಜಗತ್ ಶಿವೇನ ವಚಸಾ ತ್ವಾ ಗಿರಿಶ ಅಚ್ಛ ವದಾಮಸಿ ಯಥಾ ನಃ ಸರ್ವಂ ಇತ್ ಜಗತ್ ಅಯಕ್ಷ್ಮಂ ಸುಮನಾಗಿತಿ ಸುಮನಾಃ ಅಸತ್ ಅಧೀತಿ ಅವೋಚತ್ ಅಧಿವಕ್ತೇತ್ಯಧಿವಕ್ತಾ ಪ್ರಥಮಃ ದೈವ್ಯಃ ಬಿಷತ್ ಅಹೀನ್ ಚ ಸರ್ವಾನ್ ಜಂಭಯನ್ ಸರ್ವಾಃ ಚ ಯಾತು ಧಾನ್ಯಗಿತಿ ಯಾತು ಧಾನ್ಯಃ असौ यः ताम्रः अरुणः उत बभ्रुः सुमङ्गलगिति सुमङ्गलः ये च इमां रुद्राः अभितः दिक्षु श्रिताः सहस्रशगिति सहस्रशः अवेति येषां हेडः इमहे असौ यः अवसर्पतीत्यवसर्पति नीलग्रीवगिति नीलग्रीवः विलोहितगिति विलोहितः उत एनं गोपागिति गोपाः अदृशन् अदृशन् उदहार्य इत्युदहार्यः उत एनं विश्वा भूतानि सह दृष्टः मृडयाति नः नमः अस्तु नीलग्रीवायेति नीलग्रीवाय सहस्राक्षायेति सहस्र अक्षाय मेधुषे अथो इति ये अस्य सत्त्वानः अहं तेभ्यः अकरं नमः प्रेतिमुञ्च धन्वनः त्वम् उभयोः आर्त्न्योः ज्यां याः च ते हस्ते इषवः परेति ताः भगवगिति भगवः वप अवतत्येत्यवतत्य धनुः त्वं सहस्राक्षेति सहस्र अक्ष शतेषुध इति शत इषुधे निशीर्येति निशीर्य शल्यानां मुखा शिवः नः सुमनागिति सुमनाः भव विज्यमिति विज्यं धनुः कपर्दिनः विशल्यगिति विशल्यः बाणवानिति बाणवान् उत अनेशन् अस्य इषवः आभुः अस्य निषङ्गथिः या ते हेतिः मेढुष्टमेति मेढुः तम हस्ते बभूव ते धनुः तया अस्मान् विश्वतः त्वम् अयक्ष्मया परीति भुज नमः ते अस्तु आयुधाय अनाततायेत्यनातताय धृष्णवे उभाभ्याम् उत ते नमः बाहुभ्यामिति बाहुभ्यां तव धन्वने परीति ते धन्वनः हेतिः अस्मान् वनक्तो विश्वतः अथो इति यः इषुधिरिति शुद्धिः तव आरे अस्मत् नीति धेहि तं नमः हिरण्यबाहव इति हिरण्यबाहवे सेनान्ये इति सेनान्ये दिशां च पतये नमः नमः वृक्षेभ्यः हरिकेशेभ्य इति हरिकेशेभ्यः पशूनां पतये नमः नमः सस्पिञ्जराय त्विषीमत इति त्विषिमते पथीनां पतये नमः नमः बभ्लुषाय विव्याधिनगिति विव्याधिने अन्नानां पतये नमः नमः हरिकेशायेति हरिकेशाय उपवीतिन इत्युपवीतिने पुष्टानां पतये नमः नमः भवस्य हेत्यै जगतां पतये नमः नमः रुद्राय आतताविनगित्या आतताविने क्षेत्राणां पतये नमः नमः सूताय अहन्त्याय वनानां पतये नमः नमः रोहिताय स्थपतये वृक्षाणां पतये नमः नमः मन्त्रिणे वाणिजाय कक्षाणां पतये नमः नमः भुवन्तये वारिवस्कृतायेति वारिवः कृताय ओषधीनां पतये नमः नमः उच्चैर्घोषायेत्युच्चैः घोषाय आक्रन्दगतगित्या आक्रन्दगते पत्तीनां पतये नमः नमः कृत्स्नवीतायेति कृत्स्नवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निव्याधिनगिति निव्याधिने आव्याधिनीनामित्या आव्याधिनीनां पतये नमः नमः ककुभाय निषङ्गिनगिति निसङ्गिने स्तेनानां पतये नमः नमः निषङ्गिनगिति निसङ्गिने इषुधिमत इति इषुधिमते तस्कराणां पतये नमः नमः वञ्चते परिवञ्चत इति परिवञ्चते
स्थायूनां पतगे नमः नमः निचेरभगिति निचेरवे परिचरागेति परिचराग अरण्यानां पतगे नमः नमः सृकाविभ्यगिति सृकाविभ्यः जिघागुंसद्भ्यगिति जिघागुंसत्भ्यः मुष्णतां पतगे नमः नमः असिमद्भ्यगित्यसिमत्भ्यः नक्तं चरद्भ्यगिति चरत्भ्यः प्रकृन्तानामिति प्रकृन्तानां पतगे नमः नमः उष्णीशिने गिरिचरागेति गिरिचराग कुलुञ्चानां पतगे नमः नमः इषुमद्भ्यगिति इषुमत्भ्यः धन्वाविभ्यगिति धन्वाविभ्यः च वः नमः नमः आतन्वानेभ्यगित्या आतन्वानेभ्यः प्रतिदधानेभ्यगिति प्रतिदधानेभ्यः च वः नमः नमः आगच्छद्भ्यगित्यागच्छद्भ्यः विसृजद्भ्यगिति विसृजद्भ्यः च वः नमः नमः अस्यद्भ्यगित्यस्यद्भ्यः विद्यद्भ्यगिति विद्यद्भ्यः च वः नमः नमः आसीनेभ्यः शयानेभ्यः च वः नमः नमः स्वपद्भ्यगिति स्वपद्भ्यः जाग्रद्भ्यगिति जाग्रद्भ्यः च वः नमः नमः तिष्ठद्भ्यगिति तिष्ठद्भ्यः धावद्भ्यगिति धावद्भ्यः च वः नमः नमः सभाभ्यः सभापतिभ्यगिति सभापतिभ्यः च वः नमः नमः अश्वेभ्यः अश्वपतिभ्यगित्यश्वपतिभ्यः च वः नमः नमः आव्याधिनीभ्यगित्या आव्याधिनीभ्यः विविध्यन्तीभ्यगिति विविध्यन्तीभ्यः च वः नमः नमः उगनाभ्यः त्रिगुंहतिभ्यः च वः नमः नमः गृत्सेभ्यः गृत्सपतिभ्यगिति गृत्सपतिभ्यः च वः नमः नमः व्रातेभ्यः व्रातपतिभ्यगिति व्रातपतिभ्यः च वः नमः नमः गणेभ्यः गणपतिभ्यगिति गणपतिभ्यः च वः नमः नमः विरूपेभ्यगिति विरूपेभ्यः विश्वरूपेभ्यगिति विश्वरूपेभ्यः च वः नमः नमः महद्भ्यगिति महद्भ्यः क्षुल्लकेभ्यः च वः नमः नमः रथिभ्यगिति रथिभ्यः अरथेभ्यः च वः नमः नमः रथेभ्यः रथपतिभ्यगिति रथपतिभ्यः च वः नमः नमः सेनाभ्यः सेनानिभ्यगिति सेनानीभ्यः च वः नमः नमः क्षत्रभ्यगिति क्षत्रभ्यः संग्रहीतृभ्यगिति संग्रहीतृभ्यः च वः नमः नमः तक्षभ्यगिति तक्षभ्यः रथकारेभ्यगिति रथकारेभ्यः च वः नमः नमः कुलालेभ्यः कर्मारेभ्यः च वः नमः नमः पुञ्जिष्टेभ्यः निषादेभ्यः च वः नमः नमः इषुकृद्भ्यगिति इषुकृद्भ्यः धन्वकृद्भ्यगिति धन्वकृद्भ्यः च वः नमः नमः मृगयुभ्यगिति मृगयुभ्यः श्वनिभ्यगिति श्वनीभ्यः च वः नमः नमः श्वभ्यगिति श्वभ्यः श्वपतिभ्यगिति श्वपतिभ्यः च वः नमः नमः भवाय च रुद्राय च नमः शर्वाय च पशुपतगे इति पशुपतगे च नमः नीलग्रीवागेति नीलग्रीवाय च शितिकण्ठागेति शितिकण्ठाय च नमः कपर्दिने च व्युप्तकेशायेति व्युप्तकेशाय च नमः सहस्राक्षायेति सहस्राक्षाय च शतधन्वनगिति शतधन्वने च नमः गिरिशाय च शिपिविष्टागेति शिपिविष्टाय च नमः मेढुष्टमायेति मेढुहोतमाय च इषुमतगिति इषुमते च नमः ह्रस्वाय च वामनाय च नमः बृहते च वर्षीयसे च नमः वृद्धाय च संवृद्धनगिति संवृद्धने च नमः अग्र्याय च प्रथमाय च नमः आशवे च अजिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्व्याय च नमः ऊन्याय च अवस्वन्यायेत्यवस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमः ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजायेति पूर्वजाय च अपरजायेत्यपरजाय च नमः मध्यमाय च अपगल्भागेत्यपगल्भाय च नमः जघन्याय च बुद्धियाय च नमः सोभ्याय च प्रतिसर्यायेति प्रतिसर्याय च नमः याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च अवसान्यायेत्यवसान्याय च नमः वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवायेति प्रतिश्रवाय च नमः आशुषेनागेत्याशुसेनाय च
आशुरथायेत्याशूरथाय च नमः शूराय च अवभिन्दतगित्यवभिन्दते च नमः वर्मिणे च वरोथिने च नमः बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनायेति श्रुतसेनाय च नमः दुन्दुभ्याय च आहनन्यायेत्या आहनन्याय च नमः धृष्णवे च प्रमृषायेति प्रमृषाय च नमः दूताय च प्रहितायेति प्रहिताय च नमः निषङ्गिनगिति निसङ्गिने च इषुधिमत इति इषुधिमते च नमः तीक्ष्णेशवगिति तीक्ष्ण इषवे च आयुधिने च नमः स्वायुधायेति सु आयुधाय च सुधन्वन इति सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सोद्याय च सरस्याय च नमः नाद्याय च वैशन्ताय च नमः कूप्याय च अवट्याय च नमः वर्ष्याय च अवर्ष्याय च नमः मेघ्याय च विद्युत्यायेति विद्युत्याय च नमः ईध्र्याय च आतप्यायेत्या आतप्याय च नमः वात्याय च रेष्म्याय च नमः वास्तव्याय च वास्तुपायेति वास्तुपाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये इति पशुपतये च नमः उग्राय च भीमाय च नमः अग्रे वधायेत्यग्रे वधाय च दूरे वधायेति दूरे वधाय च नमः हन्त्रे च हनीयसे च नमः वृक्षेभ्यः हरिकेशेभ्य इति हरिकेशेभ्यः नमः ताराय नमः शम्भवगिति शम्भवे च मयोभवगिति मयः भवे च नमः शङ्करायेति शङ्कराय च मयस्करायेति मयः कराय च नमः शिवाय च शिवतरायेति शिवतराय च नमः तीर्थ्याय च कूल्याय च नमः पार्याय च अवार्याय च नमः प्रतरणायेति प्रतरणाय च उत्तरणायेत्युत्तरणाय च नमः आतार्यायेत्या आतार्याय च आलाद्यायेत्या आलाद्याय च नमः षष्प्याय च फेन्याय च नमः सिकत्याय च प्रवाह्यायेति प्रवाह्याय च नमः इरिन्याय च प्रपथ्यायेति प्रपथ्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमः गोष्ठ्यायेति गोस्थ्याय च गृह्याय च नमः तल्प्याय च गेह्याय च नमः ताट्याय च गह्वरेष्ठायेति गह्वरेस्थाय च नमः हृदयाय च निवेष्ट्यायेति निवेष्ट्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमः लोप्याय च उलप्याय च लोप्याय च उलप्याय च नमः ऊर्म्याय च नमः ऊर्व्याय च सूर्म्याय च नमः पर्ण्याय च पर्णशद्यायेति पर्णशद्याय च नमः अपगुरमानायेत्यपगुरमानाय च अभिघ्नतगित्यभिघ्नते च नमः आख्यदतगित्याख्यदते च प्रख्यदतगिति प्रख्यदते च नमः वहाकिरिकेभ्यः देवानां हृदयेभ्यः नमः विक्षीणकेभ्यगिति विक्षीणकेभ्यः नमः विचिन्वत्केभ्यगिति विचिन्वत्केभ्यः नमः आनिर्हतेभ्यगित्यानिः हतेभ्यः नमः आमीवत्केभ्यगित्यामीवत्केभ्यः द्रापे अन्धदः पते हरिः ओम्।